ओम श्री गणेशाय नमः, श्री परमात्मने नमः। परम पवित्र पुस्तक श्रीमद् भगवद् गीताये नमः। अथ पञ्चदशो अध्याय पुरुषोत्तम योग नाम। श्री भगवान उवाचः। ऊर्ध्वमूलं मदः शाखा अस्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवीत्। अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुण प्रवृत्ता विषय प्रवाला। अतश्च मूलान्यनुसन्ततानि कर्मानुबन्धे निमनुष्य लोके। न रूपमस्ये हतथोपलभ्यते नान्तो न चार्दिन् न च संप्रतिष्ठा। अस्वार्थमेनं सुविरूढमूल मशङ्गशस्त्रे न दृढेन छित्त्वा। ततः पदं तत् परिमार्गितव्यं यस्मिन् गतान् निवतन्ति भूय। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसुता पुराणे। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गे गच्छन्ति मूढा पदमव्ययन्तत्। न तद्भासयते सूर्यो न संशाङ्को न पावकः। यद्वत्त्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूत सनातन। मनः षष्ठानिन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वासय। स्तोत्रं चक्षुः स्पर्शनं च रसनं प्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानां वा गुणान्वितम्। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम्। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यश्चन्द्रमसि यश्चाग्नो तत्तेजो विधिमामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसाम्। पुष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणीनां देहमाश्रितः। प्राणा
पचाम्यनम चतुर्विधम सर्वस्य चाहम हृदि सन्निविष्टो मातः स्मृतिर्ज्ञानमपोहनं च वेदेस्त सर्वे रहमेव वेद्यो वेदांत कृतवे दविदेव चाहम द्वाविमो पुरुषो लोके क्षरक्षाक्षर एव च क्षर शर्माणि भूतानि कूटस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाह्यतः यो लोकत्रयमाविश्य बिभत्स्य व्ययैश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं सः सर्वविद भजति मां सर्वभावेन भारत इति गुह्यं तमं शास्त्रं इदं मुक्तं मया नगः एतद्बुद्ध्वा बुद्धिमानश्च कृतः कृतस्य भारत कृतः कृतस्य भारत ॐ तस्तदिति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नामः पंचदशो अध्याय समाप्त। ओम श्री कृष्णार्पणमस्तु श्री कृष्णार्पणमस्तु।